सुन्दरकाण्डम्। रामाय शाश्वतसुविस्तृतषड्गुणाय सर्वेश्वराय बलवीर्यमहार्णवाय नत्वालिलङ्घयिषुरर्णवमुत्पपात निष्पीड्यतम् गिरिवरम् पवनस्य सूनुः। चुक्षोभवारिधिरनुप्रययौ च शीघ्रम् यादो गणैः सह तदीयबलाभिकृष्टः। वृक्षाश्च पर्वतगताः पवनेन पूर्वम् क्षिप्तोर्णवे गिरिरुदागमदस्य हेतोः। श्यालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्णवे समरुतोर्वरितात्मपक्षः। हैमो गिरिः पवनजस्य तु विश्रमार्थम् उद्भिद्य वारिधिमवर्धदनेकसानुः। नैवात्र विश्रमणमैच्छदविश्रमोऽसौ निःसीमपौरुषबलस्य कुतः श्रमोऽस्य। आश्लिष्य पर्वतवरम् स ददर्श गच्छन् देवैस्तु नागजननीम् प्रहिताम् वरेण। जिज्ञासुभिर्निजबलम् तव भक्ष्यमेतु यद्यत्त्वमिच्छसि तदित्यमरोदितायाः। आस्यम् प्रविश्य सपदि प्रविनिःसृतोऽस्मात् देवाननन्द यदुतः स्मृतमेषु रक्षन्। दृष्ट्वा सुरप्रणयिताम् बलमस्य चोग्रम् देवाः प्रतुष्टुवुरमुम् सुमनोभिवृष्ट्या। तैरादृतः पुनरसौ वियतैव गच्छन् छायाग्रहम् प्रतिददर्श च सिंहिकाख्यम्। लङ्कावनाय सकलस्य च निग्रहेऽस्याः सामर्थ्यमप्रतिहतम् प्रददौ विधाता। छायामवाक्षिपदसौ पवनात्मजस्य सोऽस्याः शरीरमनुविश्य बिभेद चाशु। निःसीममात्मबलमित्यनुदर्शयानो हत्वैव तामपि विधातृवराभिगुप्ताम्। लम्बे स लम्बशिखरे निपपात लङ्का प्राकाररूपकगिरावथ सञ्चुकोच। भूत्वा बिडालसमितो निशिताम् पुरीम् च प्राप्स्यन् ददर्श निजरूपवतीम् स लङ्काम्। रुद्धो नयाश्वथ विजित्य च ताम् स्वमुष्टि पिष्टान्तयानुमत एव विवेश लङ्काम्। मार्गमाणो बहिश्चान्तः सोऽशोकवनिकातले ददर्श शिंशुपा वृक्षमूलस्थितरमाकृतिम्। नरलोकविडम्बस्य जानन् रामस्य हृद्गतम् तस्य चेष्टानुसारेण कृत्वा चेष्टाश्च संविदम्। तादृक्चेष्टा समेताया अङ्गुलीयमदात्ततः सीताया यानि चैवासन्नाकृतेस्तानि सर्वशः। भूषणानि द्विधा भूत्वा तान्येवासंस्तथैव च। अथ चूडामणिम् दिव्यम् दातुम् रामाय सा ददौ। यद्यप्येतन्न पश्यन्ति निशाचरगणास्तु ते द्युलोकचारिणः सर्वे पश्यन्त्रिषय एव च। तेषाम् विडम्बनायैव दैत्यानाम् वञ्चनाय च पश्यताम् कलिमुख्यानाम् विडम्बोऽयम् कृतो भवेत्। कृत्वा कार्यमिदम् सर्वम् विशङ्कः पवनात्मजः आत्माविष्करणे चित्तम् चक्रे मतिमताम् वरः। अथ वनमखिलम् तद्रावणस्यावलुम्प्य क्षितिरुहमिममेकम् वर्जयित्वाशु वीरः। रजनिचरविनाशम् काङ्क्षमाणोऽतिवेलम् मुहुरतिरवनादीतोरणम् चारुरोह। अथाशृणोद्दशाननः कपीन्द्रचेष्टितम् परम्। दिदेश किङ्करान् बहून् कपिर्निगृह्यतामिति। समस्तशो विमृत्यवो वराद्धरस्य किङ्कराः समासदन्महाबलम् सुरान्तरात्मनोऽङ्गजम्। 80कोटियूथपम् पुरःसराष्टकायुतम् अनेकहेतिसङ्कुलम् कपीन्द्रमावृणोद्बलम्। समावृतस्तथायुधैः सताडितश्च तैर्भृशम् चकारतान् समस्तशस्तलप्रहारचूर्णितान्। पुनश्च मन्त्रिपुत्रकान् स रावणप्रचोदितान् ममर्द सप्तपर्वतप्रभान्वराभिरक्षितान्। बलाग्रगामिनस्तथा स शर्ववाक्सुगर्वितान् निहत्य सर्वरक्षसाम् तृतीयभागमक्षिणोत्। अनौपमम् हरेर्बलम् निशम्य राक्षसाधिपः कुमारमक्षमात्मनः समम् सुतम् न्ययोजयत्। स सर्वलोकसाक्षिणः सुतम् शरैर्ववर्षः शितैर्वरास्त्रमन्त्रितैर्न चैनमभ्यचालयत्। समण्डमध्यगासुतम् समीक्ष्य रावणोपमम् तृतीय एष चांशको बलस्य हीत्यचिन्तयत्। निधार्य एव रावणः स राघवाय नान्यथा यदीन्द्रजिन्मया हतो न चास्य शक्तिरीक्ष्यते। अतस्तयोः समो मया तृतीय एष हन्यते। विचार्य चैवमाशुतम् पदोः प्रगृह्य पुप्लुवे स चक्रवद्भ्रमातुरम् विधाय रावणात्मजम्। अपोथयद्धरातले क्षणेन मारुते तनुः विचूर्णिते धरातले निजे सुते स रावणः। निशम्य शोकतापितस्तदग्रजम् समादिशत्। अथेन्द्रजिन्महाशरैर्वरास्त्रसम्प्रयोजितैः ततक्षवानरोत्तमम् न चाशकद्विचालने। अथास्त्रमुत्तमम् विधेर्युयोज सर्वदुःसहम् स तेन ताडितो हरिर्व्यचिन्तयन्निराकुलः। मया वराविलङ्घिता ह्यनेकशः स्वयम्भुवः समाननीय एव मे ततोऽत्र मानयाम्यहम्। इमे च कुर्युरत्र किम् प्रहृष्टरक्षसाम् गणाः इतीह लक्ष्यमेव मे स रावणश्च दृश्यते। इदम् समीक्ष्य बद्धवत्स्थितम् कपीन्द्रमाशुते बबन्धुरन्यपाशकैर्जगाम चास्त्रमस्य तत्। अथ प्रगृह्य तम् कपिम् समीपमानयंश्च ते निशाचरेश्वरस्य तम् स पृष्टवांश्च रावणः। कपे कुतोऽसि कस्य वा किमर्थमीदृशम् कृतम् इतीरितः स चावदत् प्रणम्य राममीश्वरम्। अवैहि दूतमागतम् दुरन्तविक्रमस्य माम् रघूत्तमस्य मारुतिम् कुलक्षये तवेश्वरम्। न चेत्प्रदास्यसि त्वरन् रघूत्तमप्रियाम् तदा स पुत्रमित्रबान्धवो विनाशमाशु यास्यसि। न रामबाणधारणे क्षमाः सुरेश्वरा अपि विरिञ्च शर्वपूर्वकाः किमुत्त्वमल्पसारकः। प्रकोपितस्य तस्य कः पुरस्थितौ क्षमो भवेत्। सुरासुरोरगादिके जगत्यचिन्त्य कर्मणः इतीरिते वधोद्यतम् न्यवारयद्विभीषणः। स पुच्छदाह कर्मणि न्ययोजयन्निशाचरान् अथास्य वस्त्रसञ्चयैः पिधाय पुच्छमग्नये। ददुर्ददाहनास्य तन्मरुत्सखो हुताशनः। ममर्ष सर्वचेष्टितम् स रक्षसाम् निरामयः। बलोद्धतश्च कौतुकात् प्रदग्धुमेव ताम् पुरीम्। ददाह चाखिलाम् पुरीम् स्वपुच्छगेन वह्निना। कृतिस्तु विश्वकर्मणोऽप्यदह्यतास्य तेजसा। सुवर्णरत्नकारिताम् स राक्षसोत्तमैः सह। प्रदह्य सर्वतः पुरीम् मुदान्वितो जगर्ज च। स रावणम् सपुत्रकम् तृणोपमम् विधाय च। तयोः प्रपश्यतोः पुरीम् विधाय भस्मसाद्ययौ। विलङ्घ्य चार्णवम् पुनः स्वजातिभिः प्रपूजितः। प्रभक्ष्य वानरेशितुर्मधुप्रभुम् समेयिवान्। रामम् सुरेश्वरमगण्यगुणाभिरामम् सम्प्राप्य सर्वकपिवीरवरैः समेतः। चूडामणिम् पवनजः पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या। रामोऽपि नान्यदनुदातुममुष्य योग्यम् अत्यन्तभक्तिभरितस्य विलक्ष्य किञ्चित्। स्वात्मप्रदानमधिकम् पवनात्मजस्य कुर्वन् समाश्लिषदमुम् परमाभितुष्टः। इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये।